दशकं 25 नरसिंह अवतारः। स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो घोरस्तवाभूद्रवः। श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतं कम्पः कश्चन सम्पपात चलितोऽप्यम्भोजभूर्विष्टरात्। दैत्ये दिक्षु विसृष्टचक्षुषि महासंरम्भिणी स्तम्भतः सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो। किं किं भीषणमेतदद्भुतमिति व्युद्भ्रान्तचित्ते सुरे विस्फुर्जद्धवलोग्ररोमविकसद्वर्ष्मा समाजृम्भताः। तप्तस्वर्णसवर्णगूर्णअतिरूक्षाक्षं सटाकेसरप्रोत्कम्प प्रणिकुम्बिताम्बरमहो जीयातवेदं वपुः। व्याप्तव्याप्तमहादरी सखमुखं खड्गोग्रवल्गन्महाजिह्वा निर्गम दृश्यमानसुमहाद्रंष्टायुगोडामरम्। उत्सर्पद्वलिभङ्गभीषणहनुं ह्रस्वस्तवीयस्तरग्रीवं पीवरदोषतोद्गत नखक्रूरां सुदूरोल्बणं। व्योमोलङ्घिघनाघनोपमघन प्रध्वाननिर्धावितस्पर्धालुप्रकरं नमामि भवत तन्नारसिंहं वपुः। नूनं विष्णुरयं निहन्यमुमिति भ्राम्यद्गदाभीषणं दैत्येन्द्रं समुपाद्रवन्तम् अधृताः दोर्भ्यां पृथुभ्याममुं। वीरो निर्गलितोऽथ खड्गफलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो। भ्राम्यन्तं दितिजाधमं पुनरपि प्रोद्गृह्य दोर्भ्यां जवात् द्वारे तोरुयुगे निपात्य नखरान् व्युत्खाय वक्षो भुवि। निर्बिन्दन् अधिगर्भनिर्भरगल रक्ताम्बुबद्धोत्सवं पायं पायमुदैरयो बहुजगत् संहारि सिंहारवान्। त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो न मद्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं चाकाद्यमाने त्वयि। भ्राम्यद्भूमिविकम्पिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरमहो दुःस्थामवस्थां ददौ। तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वां मध्ये सबमिद्धरोषमुषितं दुर्वारगुर्वारवम्। अभ्येतुं न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत। भूयोऽप्यक्षतरोषदाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः। शान्तस्त्वं करमस्य मूर्ध्नि समदाः स्तोत्रैरतोद्गायतः तस्या कामधियोऽपि ते निथवरं लोकाय चानुग्रहम्। एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयाभिध श्रुत्यन्त स्फुटगीत सर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परोलङ्घयेत् प्रह्लादप्रियहेमरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लादप्रियहेमरुत्पुरपते सर्वामयात् पाहि मां। प्रह्लादप्रियहेमरुत्पुरपते सर्वामयात् पाहि मां। श्रीकृष्णशरणं मम। गोपिका जीवनस्मरणं। गोविन्द गोविन्द।